ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः సేదుతాదనం శ్రీమహాగణాధిపతయే నమః. ప్రణో దేవి సరస్వతి వాజేభిర్వాజినీపతి తే నామ విత్రయవతు. శ్రీమహాసరస్వత్యై నమః. श्रीगुरुभ्यो नमः. हरिः ओम्. देवीं वाचमदनेन्द्रदेवास्तां विस्तरपदवा वदन्ते तानामन्त्रे समूर्तनाथे निर्वाकस्मानपतिष्ठतैतो अयं मुहूर्तः सुमुहूर्तो अस्तु. मुहूर्तकाले सूर्यादीनार्नवानां ग्रहाणामानुकूल्यफलसिद्धिरस्तु. यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात् त्वां सर्वतो देमङ्गलं शुक्लाम्बरधरं विष्णुं सतिवर्णं निर्भुजं प्रदन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. तदेव लग्नं तदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलत्तैव बलं तदेव लक्ष्मीपते. तेऽघ्रे स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीहृदयो भवतिर्ध्रुवानेतिर्मतिर्मम मृते सकलकल्याणभाजनं यत्रदायते पुरजस्तमतिर्नित्यमृदामि चरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्. येषां हृदिस्थ भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः. येषां देवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वदं पदां लोकाभिरामं श्रीरामं भूया भूया नमाम्यहं. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते. लक्ष्मीनारायणाभ्यां नमः. उमामहेश्वराभ्यां नमः. वाणीहिरण्यगर्भाभ्यां नमः. सजीवृन्दराभ्यां नमः. अरुन्धतीवतिष्ठाभ्यां नमः. श्रीसीतारामाभ्यां नमः. सर्वेभ्यो महाजनेभ्यो नमो नमः. हस्तं प्रक्षाल्य आचम्य ओं केशवाय स्वाहा. ओं नारायणाय स्वाहा. ओं माधवाय स्वाहा. गोविंदाय नमः. विष्णवे नमः. मधुसूदनाय नमः. त्रिविक्रमाय नमः. वामनाय नमः. श्रीधराय नमः. ऋषिकेशाय नमः. पद्मनाभाय नमः. दामोदराय नमः. शङ्करजनाय नमः. वासुदेवाय नमः. प्रद्युम्नाय नमः. अनिरुद्धाय नमः. प्रियोत्तमाय नमः. अथोच्युताय नमः. नारसिंहाय नमः. अच्युताय नमः. जनार्दनाय नमः. उपेन्द्राय नमः. हरये नमः. श्रीकृष्णाय नमः. उत्तिष्ठन्तो भूतविजाताः एते भूमिभारकाः एते जामविरोधेन ब्रह्मकर्म समारभे. भूः मम उपात्ता समस्तदृदक्षे द्वारा श्रीप्रणेत्रमुद्दिश्य श्रीप्रणेत्रप्रीत्यार्थोपने मुहूर्ते महाविष्णोराज्ञा प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्रार्थे वेदवराह कल्पे वैवस्वतमन्वन्त्रे कलियुगे प्रथमपादेयं भवद्विमे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलशीशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे भगवतालये भगवत्सन्निधौ समस्तेवता ब्राह्मणा हरिहरगुरुचरणसन्निधौ अस्मिन् व्यावहारिकचान्द्रमानेन स्वस्ति श्री विश्वावदनामदंवत्सरे दक्षिणायने शरदृतौ आश्वेजमासे शुक्लपक्षे सप्तम्यानुधौ वासरः वासरस्तु इंदुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गणविशेषविशिष्टायां शुभदितौ अस्य यजमान्यस्य श्रीमान् गोत्रोद्भवस्य बालवल्लिगोत्रोद्भवस्य पुण्यमुद्दलकल्याणनामधेयस्य पद्मानाम्न्याः मस्तानिनाम्न्याः प्रणतीनाम्न्याः वर्षानाम्न्याः तनुजानाम्न्याः सह कुटुम्बानां नेलबालगोत्रोद्भवस्य चन्द्रशेखरपासन्नामधेयस्य नीरजकोमलीनाम्न्याः गगनदीपनामधेयस्य शान्वितरागानाम्न्याः श्रीनुनामधेयस्य सह कुटुम्बानां नन्दीश्वरुगोत्रोद्भवस्य सन्तोषकुमारगट्टुनामधेयस्य अमरलतानाम्न्याः आदिवाहिनीनाम्न्याः सुजातानाम्न्याः सह कुटुम्बानाम् एरबालगोत्रोद्भवस्य वेङ्कटसत्यनारायणनामधेयस्य रमादेवीनाम्न्याः
चरन्ते जनामधेयस्य कीर्तननाम्न्याः सह कुटुम्बानां स्कन्दागोत्रोद्भवस्य नगेशनराज राजमल्लिनामधेयस्य कवितानाम्न्याः सह कुटुम्बानां मेनगण्डिगोत्रोद्भवस्य KVVS सुरेशबाबुनामधेयस्य पद्मावतनाम्न्याः अविनाशनामधेयस्य लैकेतनामधेयस्य सह कुटुम्बानां शिवगोत्रोद्भवस्य मुरळीनामधेयस्य महादेवीनाम्न्याः यशस्विनीनाम्न्याः सहस्रनाम्न्याः कार्तिकेयनामधेयस्य सह कुटुम्बानां वैडिपालगोत्रोद्भवस्य कापानागेश्वरराव नामधेयस्य लक्ष्मीकरुणानाम्न्याः सह कुटुम्बानां వెయ్యిన్ని ఎన్నా మున్నూరు గోత్రోద్భవస్య సుబ్రహ్మణ్యరెడ్డి నామధేయస్య ధీమనామ్న్యాः మార్జీ ప్రసాద్ రెడ్డి నామధేయస్య వృషనామ్న్యాः చంద్రబాబు రెడ్డి శ్వేత నామ్న్యాः సహ కుటుంబానాం మండలం గోత్రోద్భవస్య నగరారునామధేయస్య సుజాతం నామ్న్యాः భానుప్రసాద్ నామధేయస్య తరుణామధేయస్య సహ కుటుంబానాం पशुपुनीति गोत्रोद्भवस्य विजयकुमार यन्नामधेयस्य सह कुटुम्बानां कश्यपत गोत्रोद्भवस्य JBG कृष्णास्तनामधेयस्य पद्मावतनाम्न्याः श्रीकल्याण रामनामधेयस्य वासुदेवनामधेयस्य फणिप्रत्युषानाम्न्याः नन्दन्नामधेयस्य निखिलनामधेयस्य सह कुटुम्बानां चक्रधरनामधेयस्य बालसमितानाम्न्याः कृष्णप्रसाद शिष्टा हरिदासनामधेयस्य चन्द्रमौलिनामधेयस्य प्रसूनाम्बानाम्न्याः अनघानाम्न्याः सह कुटुम्बानां संघ ब्रह्मरुजुगोत्रोद्भवस्य अलमंड चिन्नबाबुनामधेयस्य कनकमहालक्ष्मीनाम्न्याः लक्ष्मीनारायणनामधेयस्य अविनाश साईबाबुनामधेयस्य सह कुटुम्बानां अवलागोत्रोद्भवस्य चंद्रदीप कुमार रेड्डिनामधेयस्य हरितानाम्न्याः वीरनाथरेड्डिनामधेयस्य जयसेथनरेड्डिनामधेयस्य सान्विकानाम्न्याः सह कुटुम्बानां कौण्डिन्यमहर्षिगोत्रोद्भवस्य कटकं श्रीनिवासनामधेयस्य सुनीतानाम्न्याः परिचितानाम्न्याः ऐशितानाम्न्याः धियमनाम्न्याः सह कुटुम्बानां हरितगोत्रोद्भवस्य के मल्लिकार्जुन लक्ष्मीमाधवनामधेयस्य तेजस्वीनाम्न्याः श्रीतेजस्वीनाम्न्याः मल्लिकार्जुन लक्ष्मीमाधवनामधेयस्य सह कुटुम्बानां श्रीवत्सगोत्रोद्भवस्य SVSS रामचन्द्रनामधेयस्य सत्यता दुप्पलक्ष्मीनाम्न्याः पवनकुमारनामधेयस्य श्रीवाणी महालक्ष्मीनाम्न्याः सह कुटुम्बानां पवनमहर्षिगोत्रोद्भवस्य यशशिवप्रतापनामधेयस्य वीररत्नसिंगिरीनाम्न्याः रामनामधेयस्य लक्ष्मणनामधेयस्य सह कुटुम्बानां भ्रमदलगोत्रोद्भवस्य PMP कृष्णनामधेयस्य सूर्यदत्तकृष्णलक्ष्मी भवानीनाम्न्याः षण्मुख श्रीरामशङ्करनामधेयस्य सह कुटुम्बानां नागलगोत्रोद्भवस्य पोलपल्ली श्रीनिवासरावनामधेयस्य महालक्ष्मीनाम्न्याः गोपीचन्द्रनामधेयस्य तेजवेङ्कटसायनामधेयस्य चक्रधरनामधेयस्य सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्य यस्यन्मूर्तिनामधेयस्य येर्लक्ष्मीनाम्न्याः श्रीजानाम्न्याः वरदनामधेयस्य गायत्रीनाम्न्याः सह कुटुम्बानां चिरकुनूर्लगोत्रोद्भवस्य जिल्ललमहेन्द्ररेड्डिनामधेयस्य चिरामहेन्द्रनामधेयस्य चिर शैलजानाम्न्याः इषितानाम्न्याः श्रीमहान् सहग्रीवनामधेयस्य सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्य के रमणीनाम्न्याः श्रावणगौडनामधेयस्य सृजनगौडनामधेयस्य निहांशगौडनामधेयस्य सह कुटुम्बानां देवेन्द्रगोत्रोद्भवस्य मद्दुल रामकृष्णनामधेयस्य देविकानाम्न्याः साम्बशिवराणामधेयस्य रत्नकुमारीनाम्न्याः कार्तिकनामधेयस्य सह कुटुम्बानां काशीगोत्रोद्भवस्य शेख सरदारनामधेयस्य शेख नागुर्दीनाम्न्याः शेख शहार भानुनामधेयस्य शेख अब्दुल बाशानामधेयस्य शेख विनय रियान्नाम्न्याः सह कुटुम्बानां जनकुलगोत्रोद्भवस्य पवन कल्याणामधेयस्य दीपिकानाम्न्याः जन्नारावणामधेयस्य जन्मनाम्न्याः लावण्यनाम्न्याः उज्ज्वलनामधेयस्य वेङ्कटश्रीराजनामधेयस्य सागरनामधेयस्य सह कुटुम्बानां रैतलगोत्रोद्भवस्य दासरे सञ्जीवयनामधेयस्य झान्सीराणीनाम्न्याः लक्ष्मीदेवनाम्न्याः संस्विनीनाम्न्याः महिमन्वितानाम्न्याः सह कुटुम्बानां काशीभमर्षिगोत्रोद्भवस्य एम कोकिलवल्लीनाम्न्याः कुम्भन्नामधेयस्य सतेन्नामधेयस्य केसुन्दरनामधेयस्य मीनं रेवतीनाम्न्याः सह कुटुम्बानां पशुपनेलगोत्रोद्भवस्य पुरुषोत्तमनामधेयस्य त्रिवेणीनाम्न्याः यशस्विनीनाम्न्याः गायत्रीदेवीनाम्न्याः सह कुटुम्बानां आत्रेयगोत्रोद्भवस्य उपेन्द्रभारतीनामधेयस्य पद्मजानाम्न्याः श्राव्यभारतनामधेयस्य श्वेता श्रीनिवासनामधेयस्य अथ्विका अव्यान्नाम्न्याः सह कुटुम्बानां श्रीवत्सलगोत्रोद्भवस्य वाराणसी जनमलरावनामधेयस्य रत्नकुमारनाम्न्याः धृत्यनाम्न्याः
आशिष्णां धेस्या शारदाम्बानां न्याः सह कुटुम्बानां माशान्तकुलगोत्रोद्भोस्या श्रीगुवेङ्कट नरसिंहारवणां धेस्या पद्मजाराणिनां न्याः वेङ्कटहरिसुनिनाम धेस्या सह कुटुम्बानां निम्बफलगोत्रोद्भोस्या भोजनां धेस्या सुभद्राणां न्याः श्रीनो सीतामहालक्ष्मीनां न्याः उञ्चकृष्णां धेस्या लावण्यानां न्याः सह कुटुम्बानां पुण्डरीकाक्षगोत्रोद्भवस्या जोगरवणां धेस्या चामन्तीनां न्याः तेजस्विनां न्याः ज्योत्स्नानां न्याः शकुन्तलानां न्याः सह कुटुम्बानां वस्त्रकुलगोत्रोद्भवस्या चन्द्रशेखरनामधेयस्या अनितकुमारिणां न्याः प्रशान्तसौज्ञानां न्याः विद्यासागरनामधेयस्या लावण्यानां न्याः वैभवज्योतिर्वलरी मात्व्यापारफलसिद्धिरस्तु सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्या मङ्गपतिरवणां धेस्या शारदानां न्याः राजकरणां धेस्या ज्योतिकानां न्याः सायराजेश्वरीणां न्याः अन्वितानां न्याः मौक्तिकानां न्याः वेणुगोपालराव नाम धेस्या सीताराम नाम धेस्या निहारिका नाम न्याः नित्यनां न्याः सह कुटुम्बानां जलनिधुगोत्रोद्भवस्या दुर्गा श्रीधरवानपल्लिनामधेस्या सत्यवेनिनां न्याः हर्षितानां न्याः सात्विकनामधेस्या सत्यमणिकण्ठानां धेस्या सह कुटुम्बानां केवलगोत्रोद्भवस्या चल्लानागिरिनामधेयस्या हेमबिन्दूनां न्याः तन्वीश्रीणां न्याः गोपालनां धेस्या परमेश्वरम्मनां न्याः पुट्टमल्लगोत्रोद्भवस्या ओबुलरेड्नां धेस्या रागम्मनां न्याः दोरसाम्मनां न्याः अनिल्नां धेस्या सतीशनां धेस्या सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्या कृष्णकुमारिणां न्याः मधुकृष्णां धेस्या जयन्ती पूर्णिमानां न्याः सह कुटुम्बानां क्षेमस्थैर्यधैर्यवीर्यजाभयाविरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् आचार्यमुखेन दशमहाविद्याङ्गत्वेन तत्त्वदेवता हवनं करिष्ये श्रीमहाकाली महालक्ष्मी महासरस्वती देवता अनुग्रहप्रसादफलसिद्धिरस्तु।